శ్రీమన్నారాయణీయము 25వ దశకపు శ్రీ నృసింహావతార వర్ణనం. स्तम्भे घट्टतयो हिरण्यकशिपोः कर्णौ समाचूर्णयन् आघूर्णज्जगदण्डकुण्डकुहरो घोरस्तवाभूद्रवः श्रुत्वा यङ्किल दैत्यराजहृदये पूर्वं कदाप्यश्रुतं कम्पः कश्चन सम्पपातचलितोऽपि अम्भोजभूर्विष्टरात् दैत्ये दिक्षु विसृष्टचक्षुषि महा संरम्भिणिस्तम्भतः सम्भूतन्न मृगात्मकन्न मनुजाकारं वपुस्ते विभो किं भीषणमेतदद्भुतमिति व्युद्भ्रान्तचित्ते सुरे विस्फूर्जद्धवलोग्ररोमविकसत् वर्ष्मा समाजृम्भधाः तप्तस्वर्णसवर्णगूर्णदतिरूक्षाक्षं सटाकेसरा प्रोत्कम्पप्रनिकुम्बिताम्बरमहो जीयातवेदं वपुः व्याप्तव्याप्तमहादरी सखमुखं खड्गोग्रवल्गन्महा जिह्वानिर्गमदृश्यमानसुमहा दंश्रायुगोड्डामरम् उत्सर्वद्वलिभङ्गभीषणहनुं ह्रस्वस्थवीयस्तर ग्रीवं पीवरदोषतोद्गतनख क्रूरांशुदूरोल्बणम् व्योमोल्लङ्घि घनाघनोपमघना प्रध्वाननिर्धावित स्पर्धालुप्रकरं नमामि भवतः तन्नारसिंहं वपुः नूनं विष्णुरयं निहन्यमुमिति भ्राम्यद्गदाभीषणं दैत्येन्द्रं समुपाद्रवन्तमधृता दोर्भ्यां पृथुभ्याममुं वीरो निर्गलितोऽथ खड्गफलकौ गृह्णन् विचित्रश्रमान् व्यावृण्वन् पुनरापपात भुवनग्रासोद्यतं त्वामहो भ्राम्यन्तं दितिजाधमं पुनरपि प्रोद्गृह्य दोर्भ्यां जवात् द्वारेथोरुयुगे निपात्य नखरान् व्युत्थाय वक्षो भुवि निर्भिन्दन्नधिगर्भनिर्भरगलत् रक्ताम्बुबद्धोत्सवं पायं पायमुदैरयो बहुजगत् संहारि सिंहारवान् त्यक्त्वा तं हतमाशु रक्तलहरी सिक्तोन्नमद्वर्ष्मणि प्रत्युत्पत्य समस्तदैत्यपटले चाखाद्यमाने त्वयि भ्राम्यद्भूमिविकम्पिताम्बुधिकुलं व्यालोलशैलोत्करं प्रोत्सर्पत्खचरं चराचरमहो दुःस्थामवस्थां दधौ तावन्मांसवपाकराळवपुषं घोरान्त्रमालाधरं त्वां मध्ये सभमिद्धरोषमुषितं दुर्वारगुर्वारवम् अभ्येतुन्न शशाक कोऽपि भुवने दूरे स्थिता भीरवः सर्वे शर्वविरिञ्च वासवमुखाः प्रत्येकमस्तोषता भूयोऽप्यक्षतरोषधाम्नि भवति ब्रह्माग्नया बालके प्रह्लादे पदयोर्नमत्यपभये कारुण्यभाराकुलः शान्तस्त्वं करमस्य मूर्ध्नि समधाः स्तोत्रैरथोद्गायतः तस्या कामधियोऽपि ते निथवरं लोकाय चानुग्रहम्
एवं नाटितरौद्रचेष्टितविभो श्रीतापनीयाभिदा श्रुत्यन्तस्फुटगीतसर्वमहिमन् अत्यन्तशुद्धाकृते तत्तादृङ्निखिलोत्तरं पुनरहो कस्त्वां परो लङ्घयेत् प्रह्लादप्रिय हे मरुत्पुरपते सर्वामयात् पाहि माम् प्रह्लादप्रिय हे मरुत्पुरपते सर्वामयात् पाहि माम् प्रह्लादप्रिय हे मरुत्पुरपते सर्वामयात् पाहि माम्. శ్రీ నృసింహావతార వర్ణనము అను 25వ దశకము సమాప్తము. సప్తమ స్కంధ పరిచ్ఛేదము సమాప్తం. హరే శ్రీనివాస.